श्रीहनुमत्क्रीडास्तोत्रम् नमामि रामदूतं च हनुमन्तं महाबलं शौर्यवीर्यसमायुक्तं विक्रान्तं पवनात्मजं क्रीडासुजयदानं च यशसापि समन्वितं समर्थं सर्वकार्येषु भजामि कपिनायकम् क्रीडासु देहि मे सिद्धिं जयं देहि च सत्वरं विघ्नान् विनाशयाशेषान् हनुमान् बलिनां वर बलं देहि मम स्थैर्यं धैर्यं साहसमेव च सन्मार्गेण नयत्वं मां क्रीडासिद्धिं प्रयच्छ मे वायुपुत्र महावीर स्पर्धायां देहि मे जयं त्वं हि मे हृदयस्थायी कृपया परिपालय हनुमान् रक्ष मां नित्यं विजयं देहि सर्वदा क्रीडायां च यशो देहि त्वं हि सर्वसमर्थकः यः पठेत् भक्तिमान् नित्यं हनुमत्स्तोत्रमुत्तमम् क्रीडासु जयमाप्नोति राजसम्मानमुत्तमम् नमामि रामदूतं च हनुमन्तं महाबलं शौर्यवीर्यसमायुक्तं विक्रान्तं पवनात्मजं क्रीडासु जयदानं च यशसापि समन्वितं समर्थं सर्वकार्येषु भजामि कपिनायकम् क्रीडासु देहि मे सिद्धिं जयं देहि च सत्वरं विघ्नान् विनाशयाशेषान् हनुमान् बलिनां वर बलं देहि मम स्थैर्यं धैर्यं साहसमेव च सन्मार्गेण नयत्वं मां क्रीडासिद्धिं प्रयच्छ मे वायुपुत्र महावीर स्पर्धायां देहि मे जयं त्वं हि मे हृदयस्थायी कृपया परिपालय हनुमान् रक्ष मां नित्यं विजयं देहि सर्वदा क्रीडायां च यशो देहि त्वं हि सर्वसमर्थकः यः पठेत् भक्तिमान् नित्यं हनुमत्स्तोत्रमुत्तमम् क्रीडासु जयमाप्नोति राजसम्मानमुत्तमम् नमामि रामदूतं च हनुमन्तं महाबलं शौर्यवीर्यसमायुक्तं विक्रान्तं पवनात्मजं क्रीडासु जयदानं च यशसापि समन्वितं समर्थं सर्वकार्येषु भजामि कपिनायकम् क्रीडासु देहि मे सिद्धिं जयं देहि च सत्वरं विघ्नान् विनाशयाशेषान् हनुमान् बलिनां वर बलं देहि मम स्थैर्यं धैर्यं साहसमेव च सन्मार्गेण नयत्वं मां क्रीडासिद्धिं प्रयच्छ मे वायुपुत्र महावीर स्पर्धायां देहि मे जयं त्वं हि मे हृदयस्थायी कृपया परिपालय हनुमान् रक्ष मां नित्यं विजयं देहि सर्वदा क्रीडायां च यशो देहि त्वं हि सर्वसमर्थकः यः पठेत् भक्तिमान् नित्यं हनुमत्स्तोत्रमुत्तमम् क्रीडासु जयमाप्नोति राजसम्मानमुत्तमम् नमामि रामदूतं च हनुमन्तं महाबलं शौर्यवीर्यसमायुक्तं विक्रान्तं पवनात्मजं क्रीडासु जयदानं च यशसापि समन्वितं समर्थं सर्वकार्येषु भजामि कपिनायकम् क्रीडासु देहि मे सिद्धिं जयं देहि च सत्वरं विघ्नान् विनाशयाशेषान् हनुमान् बलिनां वर
बलं देहि मम स्थैर्यं धैर्यं साहसमेव च सन्मार्गेण नय त्वं मां क्रीडासिद्धिं प्रयच्छ मे वायुपुत्र महावीर स्पर्धायां देहि मे जयं त्वं हि मे हृदयस्थायी कृपया परिपालय हनुमान् रक्ष मां नित्यं विजयं देहि सर्वदा क्रीडायां च यशो देहि त्वं हि सर्वसमर्थकः यः पठेत् भक्तिमान् नित्यं हनुमत्स्तोत्रमुत्तमम् क्रीडासु जयमाप्नोति राजसम्मानमुत्तमम् नमामि रामदूतं च हनुमन्तं महाबलं शौर्यवीर्यसमायुक्तं विक्रान्तं पवनात्मजं क्रीडासु जयदानं च यशसापि समन्वितं समर्थं सर्वकार्येषु भजामि कपिनायकं क्रीडासु देहि मे सिद्धिं जयं देहि च सत्वरं विघ्नान् विनाशयाशेषान् हनुमान् बलिनां वर बलं देहि मम स्थैर्यं धैर्यं साहसमेव च सन्मार्गेण नय त्वं मां क्रीडासिद्धिं प्रयच्छ मे वायुपुत्र महावीर स्पर्धायां देहि मे जयं त्वं हि मे हृदयस्थायी कृपया परिपालय हनुमान् रक्ष मां नित्यं विजयं देहि सर्वदा क्रीडायां च यशो देहि त्वं हि सर्वसमर्थकः यः पठेत् भक्तिमान् नित्यं हनुमत्स्तोत्रमुत्तमम् क्रीडासु जयमाप्नोति राजसम्मानमुत्तमम् नमामि रामदूतं च हनुमन्तं महाबलं शौर्यवीर्यसमायुक्तं विक्रान्तं पवनात्मजं क्रीडासु जयदानं च यशसापि समन्वितं समर्थं सर्वकार्येषु भजामि कपिनायकं क्रीडासु देहि मे सिद्धिं जयं देहि च सत्वरं विघ्नान् विनाशयाशेषान् हनुमान् बलिनां वर बलं देहि मम स्थैर्यं धैर्यं साहसमेव च सन्मार्गेण नय त्वं मां क्रीडासिद्धिं प्रयच्छ मे वायुपुत्र महावीर स्पर्धायां देहि मे जयं त्वं हि मे हृदयस्थायी कृपया परिपालय हनुमान् रक्ष मां नित्यं विजयं देहि सर्वदा क्रीडायां च यशो देहि त्वं हि सर्वसमर्थकः यः पठेत् भक्तिमान् नित्यं हनुमत्स्तोत्रमुत्तमम् क्रीडासु जयमाप्नोति राजसम्मानमुत्तमम् नमामि रामदूतं च हनुमन्तं महाबलं शौर्यवीर्यसमायुक्तं विक्रान्तं पवनात्मजं क्रीडासु जयदानं च यशसापि समन्वितं समर्थं सर्वकार्येषु भजामि कपिनायकं क्रीडासु देहि मे सिद्धिं जयं देहि च सत्वरं विघ्नान् विनाशयाशेषान् हनुमान् बलिनां वर बलं देहि मम स्थैर्यं धैर्यं साहसमेव च सन्मार्गेण नय त्वं मां क्रीडासिद्धिं प्रयच्छ मे वायुपुत्र महावीर स्पर्धायां देहि मे जयं त्वं हि मे हृदयस्थायी कृपया परिपालय हनुमान् रक्ष मां नित्यं विजयं देहि सर्वदा क्रीडायां च यशो देहि त्वं हि सर्वसमर्थकः यः पठेत् भक्तिमान् नित्यं
हनूमत्स्तोत्रमुत्तमं क्रीडासु जयमाप्नोति राजसम्मानमुत्तमं नमामि रामदूतं च हनुमन्तं महाबलं शौर्यवीर्यसमायुक्तं विक्रान्तं पवनात्मजं क्रीडासु जयदानं च यशसापि समन्वितं समर्थं सर्वकार्येषु भजामि कपिनायकं क्रीडासु देहि मे सिद्धिं जयं देहि च सत्वरं विघ्नान् विनाशयाशेषान् हनुमान् बलिनां वर बलं देहि मम स्थैर्यं धैर्यं साहसमेव च सन्मार्गेण नयत्वं मां क्रीडासिद्धिं प्रयच्छ मे वायुपुत्रमहावीर स्पर्धायां देहि मे जयं त्वं हि मे हृदयस्थायी कृपया परिपालय हनुमान् रक्ष मां नित्यं विजयं देहि सर्वदा क्रीडायां च यशो देहि त्वं हि सर्वसमर्थकः यः पठेत् भक्तिमान् नित्यं हनूमत्स्तोत्रमुत्तमं क्रीडासु जयमाप्नोति राजसम्मानमुत्तमं नमामि रामदूतं च हनुमन्तं महाबलं शौर्यवीर्यसमायुक्तं विक्रान्तं पवनात्मजं क्रीडासु जयदानं च यशसापि समन्वितं समर्थं सर्वकार्येषु भजामि कपिनायकं क्रीडासु देहि मे सिद्धिं जयं देहि च सत्वरं विघ्नान् विनाशयाशेषान् हनुमान् बलिनां वर बलं देहि मम स्थैर्यं धैर्यं साहसमेव च सन्मार्गेण नयत्वं मां क्रीडासिद्धिं प्रयच्छ मे वायुपुत्रमहावीर स्पर्धायां देहि मे जयं त्वं हि मे हृदयस्थायी कृपया परिपालय हनुमान् रक्ष मां नित्यं विजयं देहि सर्वदा क्रीडायां च यशो देहि त्वं हि सर्वसमर्थकः यः पठेत् भक्तिमान् नित्यं हनूमत्स्तोत्रमुत्तमं क्रीडासु जयमाप्नोति राजसम्मानमुत्तमं नमामि रामदूतं च हनुमन्तं महाबलं शौर्यवीर्यसमायुक्तं विक्रान्तं पवनात्मजं क्रीडासु जयदानं च यशसापि समन्वितं समर्थं सर्वकार्येषु भजामि कपिनायकं क्रीडासु देहि मे सिद्धिं जयं देहि च सत्वरं विघ्नान् विनाशयाशेषान् हनुमान् बलिनां वर बलं देहि मम स्थैर्यं धैर्यं साहसमेव च सन्मार्गेण नयत्वं मां क्रीडासिद्धिं प्रयच्छ मे वायुपुत्रमहावीर स्पर्धायां देहि मे जयं त्वं हि मे हृदयस्थायी कृपया परिपालय हनुमान् रक्ष मां नित्यं विजयं देहि सर्वदा क्रीडायां च यशो देहि त्वं हि सर्वसमर्थकः यः पठेत् भक्तिमान् नित्यं हनूमत्स्तोत्रमुत्तमं क्रीडासु जयमाप्नोति राजसम्मानमुत्तमं नमामि रामदूतं च हनुमन्तं महाबलं शौर्यवीर्यसमायुक्तं विक्रान्तं पवनात्मजं क्रीडासु जयदानं च यशसापि समन्वितं समर्थं सर्वकार्येषु भजामि कपिनायकं क्रीडासु देहि मे सिद्धिं जयं देहि च सत्वरं विघ्नान् विनाशयाशेषान्
हनुमान् बलिनां वर बलं देहि मम स्थैर्यं धैर्यं साहसमेव च सन्मार्गेण नयत्वं मां क्रीडासिद्धिं प्रयच्छ मे वायुपुत्र महावीर स्पर्धायां देहि मे जयं त्वं हि मे हृदयस्थायी कृपया परिपालय हनुमान् रक्ष मां नित्यं विजयं देहि सर्वदा क्रीडायां च यशो देहि त्वं हि सर्वसमर्थकः यः पठेत् भक्तिमान् नित्यं हनुमत्स्तोत्रमुत्तमं क्रीडासु जयमाप्नोति राजसम्मानमुत्तमं नमामि रामदूतं च हनुमन्तं महाबलं शौर्यवीर्यसमायुक्तं विक्रान्तं पवनात्मजं क्रीडासु जयदानं च यशसापि समन्वितं समर्थं सर्वकार्येषु भजामि कपिनायकं क्रीडासु देहि मे सिद्धिं जयं देहि च सत्वरं विघ्नान् विनाशयाशेषान् हनुमान् बलिनां वर बलं देहि मम स्थैर्यं धैर्यं साहसमेव च सन्मार्गेण नयत्वं मां क्रीडासिद्धिं प्रयच्छ मे वायुपुत्र महावीर स्पर्धायां देहि मे जयं त्वं हि मे हृदयस्थायी कृपया परिपालय हनुमान् रक्ष मां नित्यं विजयं देहि सर्वदा क्रीडायां च यशो देहि त्वं हि सर्वसमर्थकः यः पठेत् भक्तिमान् नित्यं हनुमत्स्तोत्रमुत्तमं क्रीडासु जयमाप्नोति राजसम्मानमुत्तमं नमामि रामदूतं च हनुमन्तं महाबलं शौर्यवीर्यसमायुक्तं विक्रान्तं पवनात्मजं क्रीडासु जयदानं च यशसापि समन्वितं समर्थं सर्वकार्येषु भजामि कपिनायकं क्रीडासु देहि मे सिद्धिं जयं देहि च सत्वरं विघ्नान् विनाशयाशेषान् हनुमान् बलिनां वर बलं देहि मम स्थैर्यं धैर्यं साहसमेव च सन्मार्गेण नयत्वं मां क्रीडासिद्धिं प्रयच्छ मे वायुपुत्र महावीर स्पर्धायां देहि मे जयं त्वं हि मे हृदयस्थायी कृपया परिपालय हनुमान् रक्ष मां नित्यं विजयं देहि सर्वदा क्रीडायां च यशो देहि त्वं हि सर्वसमर्थकः यः पठेत् भक्तिमान् नित्यं हनुमत्स्तोत्रमुत्तमं क्रीडासु जयमाप्नोति राजसम्मानमुत्तमं नमामि रामदूतं च हनुमन्तं महाबलं शौर्यवीर्यसमायुक्तं विक्रान्तं पवनात्मजं क्रीडासु जयदानं च यशसापि समन्वितं समर्थं सर्वकार्येषु भजामि कपिनायकं क्रीडासु देहि मे सिद्धिं जयं देहि च सत्वरं विघ्नान् विनाशयाशेषान् हनुमान् बलिनां वर बलं देहि मम स्थैर्यं धैर्यं साहसमेव च सन्मार्गेण नयत्वं मां क्रीडासिद्धिं प्रयच्छ मे वायुपुत्र महावीर स्पर्धायां देहि मे जयं त्वं हि मे हृदयस्थायी कृपया परिपालय हनुमान् रक्ष मां नित्यं विजयं देहि सर्वदा क्रीडायां च यशो देहि त्वं हि सर्वसमर्थकः
यः पठेद् भक्तिमान् नित्यं हनुमत्स्तोत्रमुत्तमम् क्रीडासु जयमाप्नोति राजसम्मानमुत्तमम् नमामि रामदूतं च हनुमन्तं महाबलं शौर्यवीर्यसमायुक्तं विक्रान्तं पवनात्मजं क्रीडासु जयदानं च यशसापि समन्वितं समर्थं सर्वकार्येषु भजामि कपिनायकं क्रीडासु देहि मे सिद्धिं जयं देहि च सत्वरं विघ्नान् विनाशयाशेषान् हनुमान् बलिनां वर बलं देहि मम स्थैर्यं धैर्यं साहसमेव च सन्मार्गेण नयत्वं मां क्रीडासिद्धिं प्रयच्छ मे वायुपुत्र महावीर स्पर्धायां देहि मे जयं त्वं हि मे हृदयस्थायी कृपया परिपालय हनुमान् रक्ष मां नित्यं विजयं देहि सर्वदा क्रीडायां च यशो देहि त्वं हि सर्वसमर्थकः यः पठेद् भक्तिमान् नित्यं हनुमत्स्तोत्रमुत्तमम् क्रीडासु जयमाप्नोति राजसम्मानमुत्तमम् नमामि रामदूतं च हनुमन्तं महाबलं शौर्यवीर्यसमायुक्तं विक्रान्तं पवनात्मजं क्रीडासु जयदानं च यशसापि समन्वितं समर्थं सर्वकार्येषु भजामि कपिनायकं क्रीडासु देहि मे सिद्धिं जयं देहि च सत्वरं विघ्नान् विनाशयाशेषान् हनुमान् बलिनां वर बलं देहि मम स्थैर्यं धैर्यं साहसमेव च सन्मार्गेण नयत्वं मां क्रीडासिद्धिं प्रयच्छ मे वायुपुत्र महावीर स्पर्धायां देहि मे जयं त्वं हि मे हृदयस्थायी कृपया परिपालय हनुमान् रक्ष मां नित्यं विजयं देहि सर्वदा क्रीडायां च यशो देहि त्वं हि सर्वसमर्थकः यः पठेद् भक्तिमान् नित्यं हनुमत्स्तोत्रमुत्तमम् क्रीडासु जयमाप्नोति राजसम्मानमुत्तमम् नमामि रामदूतं च हनुमन्तं महाबलं शौर्यवीर्यसमायुक्तं विक्रान्तं पवनात्मजं क्रीडासु जयदानं च यशसापि समन्वितं समर्थं सर्वकार्येषु भजामि कपिनायकं क्रीडासु देहि मे सिद्धिं जयं देहि च सत्वरं विघ्नान् विनाशयाशेषान् हनुमान् बलिनां वर बलं देहि मम स्थैर्यं धैर्यं साहसमेव च सन्मार्गेण नयत्वं मां क्रीडासिद्धिं प्रयच्छ मे वायुपुत्र महावीर स्पर्धायां देहि मे जयं त्वं हि मे हृदयस्थायी कृपया परिपालय हनुमान् रक्ष मां नित्यं विजयं देहि सर्वदा क्रीडायां च यशो देहि त्वं हि सर्वसमर्थकः यः पठेद् भक्तिमान् नित्यं हनुमत्स्तोत्रमुत्तमम् क्रीडासु जयमाप्नोति राजसम्मानमुत्तमम् नमामि रामदूतं च हनुमन्तं महाबलं शौर्यवीर्यसमायुक्तं विक्रान्तं पवनात्मजं क्रीडासु जयदानं च यशसापि समन्वितं समर्थं सर्वकार्येषु भजामि कपिनायकं क्रीडासु देहि मे सिद्धिं जयं देहि च सत्वरं
विघ्नान् विनाशयाशेषान् हनुमान् बलिनां वर बलं देहि मम स्थैर्यं धैर्यं साहसमेव च सन्मार्गेण नयत्वं मां क्रीडासिद्धिं प्रयच्छ मे वायुपुत्र महावीर स्पर्धायां देहि मे जयं त्वं हि मे हृदयस्थायी कृपया परिपालय हनुमान् रक्ष मां नित्यं विजयं देहि सर्वदा क्रीडायां च यशो देहि त्वं हि सर्वसमर्थकः यः पठेत् भक्तिमान् नित्यं हनुमत्स्तोत्रमुत्तमं क्रीडासु जयमाप्नोति राजसम्मानमुत्तमं नमामि रामदूतं च हनुमन्तं महाबलं शौर्यवीर्यसमायुक्तं विक्रान्तं पवनात्मजं क्रीडासु जयदानं च यशसापि समन्वितं समर्थं सर्वकार्येषु भजामि कपिनायकं क्रीडासु देहि मे सिद्धिं जयं देहि च सत्वरं विघ्नान् विनाशयाशेषान् हनुमान् बलिनां वर बलं देहि मम स्थैर्यं धैर्यं साहसमेव च सन्मार्गेण नयत्वं मां क्रीडासिद्धिं प्रयच्छ मे वायुपुत्र महावीर स्पर्धायां देहि मे जयं त्वं हि मे हृदयस्थायी कृपया परिपालय हनुमान् रक्ष मां नित्यं विजयं देहि सर्वदा क्रीडायां च यशो देहि त्वं हि सर्वसमर्थकः यः पठेत् भक्तिमान् नित्यं हनुमत्स्तोत्रमुत्तमं क्रीडासु जयमाप्नोति राजसम्मानमुत्तमं नमामि रामदूतं च हनुमन्तं महाबलं शौर्यवीर्यसमायुक्तं विक्रान्तं पवनात्मजं क्रीडासु जयदानं च यशसापि समन्वितं समर्थं सर्वकार्येषु भजामि कपिनायकं क्रीडासु देहि मे सिद्धिं जयं देहि च सत्वरं विघ्नान् विनाशयाशेषान् हनुमान् बलिनां वर बलं देहि मम स्थैर्यं धैर्यं साहसमेव च सन्मार्गेण नयत्वं मां क्रीडासिद्धिं प्रयच्छ मे वायुपुत्र महावीर स्पर्धायां देहि मे जयं त्वं हि मे हृदयस्थायी कृपया परिपालय हनुमान् रक्ष मां नित्यं विजयं देहि सर्वदा क्रीडायां च यशो देहि त्वं हि सर्वसमर्थकः यः पठेत् भक्तिमान् नित्यं हनुमत्स्तोत्रमुत्तमं क्रीडासु जयमाप्नोति राजसम्मानमुत्तमं नमामि रामदूतं च हनुमन्तं महाबलं शौर्यवीर्यसमायुक्तं विक्रान्तं पवनात्मजं क्रीडासु जयदानं च यशसापि समन्वितं समर्थं सर्वकार्येषु भजामि कपिनायकं क्रीडासु देहि मे सिद्धिं जयं देहि च सत्वरं विघ्नान् विनाशयाशेषान् हनुमान् बलिनां वर बलं देहि मम स्थैर्यं धैर्यं साहसमेव च सन्मार्गेण नयत्वं मां क्रीडासिद्धिं प्रयच्छ मे वायुपुत्र महावीर स्पर्धायां देहि मे जयं त्वं हि मे हृदयस्थायी कृपया परिपालय हनुमान् रक्ष मां नित्यं विजयं देहि सर्वदा क्रीडायां च यशो देहि
त्वं हि सर्वसमर्थकः यः पठेत् भक्तिमान् नित्यं हनुमत्स्तोत्रमुत्तमं क्रीडासु जयमाप्नोति राजसम्मानमुत्तमम् इति श्रीहनुमत्क्रीडास्तोत्रं सम्पूर्णम्।